नमो भगवते वासुदेवाय। श्रीमद् भगवद गीता नवम अध्याय राजगुह्य योग। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यम् अनसूयवे ज्ञानं विज्ञानसहितं यस्त्वमक्षसे अशुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षापगमं धर्मं सुसुखं कर्तुमव्ययम्। अश्रद्धधान पुरुष धर्मस्य परन्तप अप्राप्यो मां निवर्तन्ते मृत्यु संसारवर्त्मनि। मया ततमिदं सर्वं जगत् अव्यक्तमूर्तिना मस्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्थानि भूतानि पश्य मे योगमक्षरं भूतभिन्न च भूतस्थो ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र महान् तथा सर्वाणि भूतानि मस्थानि तोपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं समवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णं मवंसं प्रकृतिं वसात्। न च ममतानि कर्माणि निबन्धन्ति धनञ्जय उदासीन वदासीनम् अस्वक्तातेषु कर्मसु। मया दक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्भिः परिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितां परां भावमजानन्तो मम भूतमहेश्वरम्। मोघशामोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रितः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः भजन्तनन्यमानसो ज्ञाता भूतादिमव्ययम्। सततं कीर्तयन्तो मां यजन्तश्च दृढव्रतः अनन्यश्च मां भक्तो अनित्ययुक्ता उपासते। ज्ञानयज्ञानचापन्ने यजन्त मामुपासते एकत्वेन पृथक्तेन बहुधा विश्यतो मुखम्। अहं त्रुतुरहं यज्ञो सदा अहमहमौषधम् मन्त्र अहमहमेवाज्य अहमग्निरहमृतम्। पिता अहं जगतो माता धाता पितामहः वेदं पवित्रमोङ्कार ऋक्सामयजुरेवचः। गतिर्भर्ता प्रभु साक्षी निवासं शरणं सुरेत् प्रभवो प्रलयं स्थानं निधानं बीजमव्ययम्। तपमहं वर्षं निगृहामि सृजामि च अमृतं चैव मृत्युश्च सदा सच्चाहमर्जुन। त्रिवेदमां समपाभूतपापा
यस्कैर्विष्णु सर्गतिं पार्थयन्ते ते पूर्णमासाद सुरेन्द्रलोका अश्नन्ति दिव्यान् दिवि देवभोगान् ते तां भुक्ता सर्वलोकां विशालां क्षीणे पुण्ये मर्त्यलोकां विशान्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामालवन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते ते तु तेषां नित्यवियुक्तानां योगक्षेम वहाम्यहम् यः पन्नन् देवता भक्ता यजन्ते श्रद्धान्वितः ते अपि मामेव कौन्तेय यजन्त विधिपूर्वकम् अहं हि सर्वयज्ञानां भक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्ते न तस्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रतः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यमे भक्ता प्रयच्छति तदहं भुक्तपरिताम् अस्मानि प्रयतात्मनः यत् करोसि यदश्नासि यज्जुहोसि ददासि यत् तत्त्वोऽसि कौन्तेय तत् कुरु समत्परायणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनै सन्न्यासयुक्तात्मा विमुक्तो मामुपश्यसि सम अहं सर्वभूतेषु न मे देहस्ते न प्रियः ये भजन्ति तु मां भक्ता मयि ते तेषु चाप्यहम् अपि च सुराचार्यो भजते मामनन्यवाक् साधुरेव समन्तव्य समग्रप्रसिद्धः हि सः क्षिप्रं भवति धर्मात्मा सच्चञ्चन्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्ता प्रनश्यति मां हि पार्थ व्यपाश्रित्य योऽपि सुपापयनः श्रियवैश्यस्तथा शूद्रा स्तेऽपि यान्ति परां गतिम् किं पूर्णब्रह्मणा पूर्णा भक्ता राजर्षयस्तथा अनित्यं सुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामेवैश्यसि युक्तव्यम् आत्मानं मत्परायणः हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। इति गुरुतम ज्ञान विषयक राजगुह्य योग नामक श्रीमद् भगवद गीतार नवम अध्याय श्लोकावली समाप्त। हरे कृष्ण।